स्वस्ति नो बृहस्पतिर्दधातु बृहदशवामरुताः वृष्णिमातरः शुभाञ्जावानो विदधे कुजगमयः अग्निजिह्वामनवः सूरचक्षसो विषवेनो देवा गमन्निहावतराङ्कारणे वेदृणोयामदेवा भदरां पश्येमाक्षविद्याजतराः स्थिरैरङ्गे तुष्टो वागोसस्तनो विर्व्यशेमहि देवहितञ्जदायो शतमेन्नो शरदो अन्तिदेवाजतरा नक्षकरा जरसन्तानो नाम पुतरासो जलनापितारो भवन्ति वानो मदयारिकातायुर्वन्तो आदितिर्यो राधितिरन्तरिक्षामधितिर्माता सा पिता सा पुतराः विषवे देवा आदितिः पञ्चजना आदितिर्जातमधिर्जालितवाम्बा यो शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विषवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यतो यथा धमीयते ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुराजिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः हिरण्यगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः माता पितृगणकमलेभ्यो नमः देवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः देवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः